श्री हरि शरणम। आप सभी को जय श्री राधे, जय श्री कृष्णा। अगर आप कर्मकांड, पूजा मंत्र विधि, स्तोत्र, व्रत कथा व सनातन धर्म से जुड़ी समस्त जानकारी प्राप्त करना चाहते हैं तो इस YouTube चैनल को अभी सब्सक्राइब करें। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत माहात्म्ये चतुर्थोऽध्यायः। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरो लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारो कौस्तुभेन विराजिता कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दशिनमूर्तिर्मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथा श्रवणार्थं ते गूढरूपेण संस्थिता तदा जय जयारावो रसपुष्टिरलौकिके चूर्णप्रसूनवृष्टिश्च मुहुशङ्खरवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढाः शठाये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो निलोके ननु नास्ति किञ्चित् चित्तस्य साधौ शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैव कथासमानं भुवि नास्ति चान्यत् के विशुद्ध्यं कि वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः कुमाराऊचुः हे मानवा पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धाः कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पितृमातृदूषकास्तृष्णाकुलाश्चाश्रमधर्मवर्जिताः एदाम्भिका मत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्छलछद्मकारिणः क्रूराः पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठहटेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्यामि इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वम् अभूतपत्तनमुत्तमं यत्र वर्णाः स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रौतस्मार्तेषु निष्णातो द्वितीव इव भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया धुन्धली स्मृता सौभाग्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्ता रता क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतोः प्रेम्णा दम्पत्यो रममाणयोः अर्थाः कामास्तयोरासन् न सुखाय गृहादिकं पश्चाद्धर्माः समारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवांसांसि दिनेभ्यो यच्छतः सदा धनार्धं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम्
एकदा साधुजो दुःखाद् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितो जाटस्तडागं समुपेयवान् पीत्वा जलं निषण्णस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तो विप्रो यातस्तदन्तिकं नत्वा चापादयोस्तस्य निःश्वसन् संस्थितः पुरः यतिरुवाच कथं रोदिषि विप्रत्वं का ते चिन्ता बलीयसी वद त्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणम् ब्राह्मणोवाच किं ब्रवीमि दुःखं पूर्वपापेन सञ्चितं मदीयाः पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते मद्यतं नैव गृह्णन्ति प्रीत्या देवादुजातयः प्रजादुःखेन शून्योऽहं प्राणास्त्यक्तो मिहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्ध्यत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भागस्यानपत्यस्य किमितो जीवितेन मे इत्युक्त्वा सा रुरोद्धोच्चैस्तत्पार्श्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाभूद्गरीयसे तद भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चात् विप्रमुचे सविस्तरं यतिरुवाच मुञ्चा ज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तोषमासाद्य त्यज संसारवासनां शृणु विप्र मया तेद्य प्रारब्धं तो विलोकितं सप्तजन्मावधि तव पुत्रो नैव च सन्ततेः सगरो दुःखा मवापाङ्ग पुरा तथा रे मुञ्चाद्य कुटुम्बासां सन्न्यासे सर्वथा सुखं ब्राह्मणोवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत्याजाप्यहं प्राणास्त्वदग्रे शोकमूर्छितः पुत्रादिसुखहीनोऽयं सन्न्यासा शुष्क एव हि गृहस्था सरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् सा तपोधनः चित्रकेतुर्गतः कष्टं विधिलेखविमार्जनात् नायास्यसि सुखं पुत्राद् यथा दैव हतोद्यमः अतो हठेन युक्तोऽसि ह्यर्थिनं किं वदाम्यहम् तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादानम् एकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रोऽति निर्मलः एवमुक्त्वा ययो योगी विप्रस्तु गृहमागतः पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिला तस्य सखाग्रे चारुरोधः अहो चिन्ता मोहोत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भः स्याद् गर्भेणोदरवृद्धिता स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत् दैवाद्घाटी व्रजेत् ग्रामे पलायेद् गर्भणी कथं सुखवन्निवसेद् गर्भस्तं कुक्षे कथमुत्सृजेत् तिर्यक्षेदागतो गर्भस्तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे मन्दायां मयि सर्वस्वं ननान्दा संहरेत् तदा सत्यशौचादिनियमो दुराराध्य सदृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्ध्या वा विधवा नारी सुखनी चेति मे मतिः एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं चेति तयेरितम् एकदा भगिनी तस्य तद्गृहं सोख्यया गता तदग्रे कथितं सर्वं चिन्तेयं महती मे दुर्बला तेन दुःखेन ह्यनुजे करवाणि किं सा ब्रवीन्मम गर्भोस्ते तं दास्यामि प्रसूतितः तावत्कालं सगर्भेव गुप्ता तिष्ठा गृहे सुखं वित्तं त्वं मत्पतेर्यक्ष स ते दास्यति बालकं षण्मासिको मृतो बाल इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलमर्पय धेनवै त्वं परीक्षार्थं तु साम्प्रतं
तत्तदाचारितं सर्वं तथैव स्त्री स्वभावतः। अथ कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्धलिं ददौ। तया च तथितं कथितं भर्त्रे प्रसूतः सुखमर्भकः लोकस्य सुखमुत्पन्ना मात्मदेव प्रचोदयात्। ददौ दानं दुजातिभ्यो जातकर्म विधाय च गीतवादित्र घोषोऽभूत् तद्वारे मङ्गलं बहु। भरतोरग्रे ब्रवीदवाक्यं स्तन्यं नास्ति कुचे मम अन्यस्ततन्येन निर्दुग्धा कथं पुष्णामि बालकम्। मस्तुश्च प्रसूताया मृतो बालस्तु वर्तते तामाकार्य गृहे रक्षा साते अर्भं पोषयिष्यते। पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य दुन्धकारेति नाम मात्रा प्रतिष्ठितं। त्रिमासे निर्गते चाथ साधेनुः सुसुवेर्भकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं। दृष्ट्वा प्रसन्नो विप्रस्तो संस्कारान् स्वयमादधे मत्वाश्चर्यं जना सर्वे दिदृक्षार्थं समागतः। भाग्योदयोऽधुना जाता आत्मदेवस्य पश्यता धेनवा बालः प्रसूतस्तु देवरूपीति कौतुकं नाज्ञातं तद्रहस्यं तु केनापि विधियो गतः। गोकर्णं तु सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कियत्कालेन तौ जातौ तरुणौ तनया बुभौ। गोकर्णः पण्डितो ज्ञानी धुन्धकारी महाखलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च स्वहस्तेन भोजनं। चौरः सर्वजनद्वेषे परवेश्म प्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे निपातयत। हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्ता सुसङ्गतः। तेन वेश्या कुसङ्गेन पित्रं वित्तं तु नाशितम् एकदा पितरौ ताड्य पात्राणि स्वयमाहरत। तत्पिता कृपणः प्रोचेर् धनहीनोरुरोधः वन्धत्वं तु समाचीनं कुपुत्रो दुःखदायकः। क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणास्त्यजामि दुःखेन हा कष्टं मम संस्थितं। तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन्। असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवान् ज्वलते निशम्। न चेन्द्रस्य सुखं किञ्चिन् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः। मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गते निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज। तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम्। अन्धकूपे स्नेहपाशे बद्धा पङ्गुरहं शठा कर्मणा पतितो नूनं मामुद्धर दयानिधे। गोकर्ण उवाच देहेऽस्तिमांसरुधिरे विमतिं त्यजत्वं जायासुतादिषु सदा ममतां विमुञ्च। पश्यानि जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भवभक्तिनिष्ठः। धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्य साधुपुरुषान् जयि कामतृष्णाम्। अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवा कथारसमहो नितरां पिबत्वम्। एवं सुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः। युक्तो हरेरनुदिनं परिचर्य आसौ श्रीकृष्णमापनियतं दशमस्य पाठात्। ओम जय जय श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थोस्तवः। श्रीकृष्णार्चरण कमलार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।